त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं शर्धो मारुतं वृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विधतः पासि नुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्धिरण्यरूपमनसे कृणुध्वम् अग्निर्होतानिशसादाय जीयानुपस्थे मातुः सुरभावुलोके युवा कविः पुरुनिष्टः ऋतवा धर्ता कृष्णीनामुतमज्झयिद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुरागा आसुरभिर्वसानो भद्रामकर्देवहूतिं नो अद्य अक्रन्ददग्निस्तनयन्निमज्जौ क्षाम रेरिह द्विरुध समज्ञन् सद्यो जज्ञानो विहीमिद्धो ख्यदारोदसि भानुना भात्यन्तः त्वे वसूनि पूर्वणीकहोतर्दोषा वस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधिरे पावके तुभ्यं ता अङ्गिरस्तमविश्वा सुक्षितयः पृथक् अग्ने कामाय येमिरे अस्यामतं काममग्ने तवोत्यस्याम रयिगुं रयिव सुवीरम् अस्याम वाजमभिवाजयन्तोश्चाम जुम्नमजराजरन्ते श्रेष्ठं यविष्टभारताग्ने जुमन्तमाभरा वसो पुरुस्पृहगुं रयिम् सस्मितानस्तन्यतूरोचनस्ता अजरेभिर्नानदद्भिर्यविष्ठः यः पावकः पुरुतमः पुरूणि पृथून्यग्निरनुयाति भर्वन् आयुष्ठे विश्वतो दधदयमग्निर्वरेण्यः पुनस्ते प्राण आयति परा यक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयोनिरेधी घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणि अग्ने जनामि सुष्ठुतिम् दिवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणा अज समिन्धानयेनञ्जरते स्वाधीः शुचिपावकवञ्जोऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवृण्याब्जद्यौ दुर्मर्षमायुः श्रियेरुचानः अग्निरमृतो अभवद्वयोभिः यदेनं जौरजनयत्सुरेताः आयदिशे नृपतिं तेज आन चुच्छिरेतो निषिक्तं जौरभीके अग्निः शर्धमनवज्जं युवानग्गुं स्वाधियं जनयत्सूदयच्च
स तेजीयसा मनसात्मोत उत शिक्ष स्वपत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमाभर जुम्नश्च प्रासहारयिम् विश्वायश्चर्षणीरभ्यास वाजेषु सासहत् तमग्ने पृतनासह गुं रयिगुं सह स्व आभरा त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वुक्षान्नाय वशान्नाय सोम पृष्ठाय वेधसे स्तोमैर्विधेमाग्नये वद्माहि सूनो अस्यद्मसद्वाचक्रे अग्निर्जनुषाज्वान्नम् सत्त्वन्नवूर्जसनवूर्जन्धाराजेवजेर वृकेक्षे एष्यन्तः अग्न आयुगुंषि पवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुनाम् अग्ने पवस्वस्वपा अस्मे वच्च सुवीर्यम् दधत्पोषगुं रयिं मयि अग्ने पावकरोचिषा मन्द्रजा देवजिह्वया आदेवान् बक्षियक्षि च स नः पावकदी दिवोऽग्ने देवागुं इहावहा उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिः कविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्तयीरते तव ज्योतिगुं शच्ययः